आहोहयज्ञिरे तस्मात् यत्पुरुषं व्यगतुः कविगां व्यकल्पयन् मुखं किमस्य कौ बाहुरुपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरुकस्य यद्वैशः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुसूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्षोऽद्यौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्राः तथा लोकागम् अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वा विवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशस्य तस्रः तमेवं विद्वान् अमृतमिह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनागम् अभिमानः सजन्ते यत्र पूर्वे साध्यासदः पृथिव्यैरसाः च विश्वकर्मणः समवर्तदाधि तस्य त्वष्टाभितरूपमेधि तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृतमिह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्नः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मणं जनयन्तः देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे क्लेशते लक्ष्मीश्च पत्न्यौ अहोरात्रे आश्ये नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा ॐ शान्ति शान्ति शान्तिः नारायण सूत्र सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं
നാരായണം മഹാജ്ഞേയം വിശ്വാത്മാനം പരായണം നാരായണ പരോ ജ്യോതിരാത്മാ നാരായണ പരഃ നാരായണ പരം ബ്രഹ്മതത്വം നാരായണ പരഃ നാരായണ പരോ ധ്യാനം നാരായണ പരഃ യച്ഛകിഞ്ചിത് ജഗത് സർവം ദൃശ്യത്തെ ശ്രൂയത്തെ വാ അന്തർബഹിസ്തത് സർവം വ്യാപ്യ നാരായണ സ്ഥിതഃ അനന്തമവ്യയം കവിഗും സമുദ്രേന്ദ്രം വിശ്വശംഭുവം പദ്മഘോഷപ്രദീപാശകം ഹൃദയം ചാപ്യധോമുഖം അധോ ദൃഷ്ട്യാപിതസ്യാന്തെ നാഭ്യാമുപരി തിഷ്ഠതി ജ്വാലമാലാകുലം ഭാവി വിശ്വസ്യായതനം മഹത് സന്തതകും ശിലാഭിസ്തുലം ഭക്ത്യാകോശസന്നിഭം തസ്യാന്തെ സുശിലകും സൂക്ഷ്മം തസ്മിൻ സർവം പ്രതിഷ്ഠിതം തസ്യ മധ്യേ മഹാനഗ്നിർവിശ്വാചിർവിശ്വതോ മുഖഃ സോഗ്രഭുവിഭജൻ തിഷ്ഠന്നാഹാരമധരകവിഃ ദിവ്യഗോധ്വമധശ്ചായി യസ്മയസ്തസ്യ സന്തതാ സന്ദാപയതി സ്വം ദേഹമാപാതതലമസ്തവഃ തസ്യ മധ്യേ വഹ്നിശിഖാ അണിയോർധ്വാ വ്യവസ്ഥിതഃ നീയതോ യതമധ്യസ്ഥാ വിദ്യുല്ലേഖേ വഭാസ്വരാ നീവാരശൂകവത്തന്നി പീതാഭാസ്വത്യനോപമാ തസ്യാः ശിഖായാ മധ്യേ പരമാത്മാ വ്യവസ്ഥിതഃ स ब्रह्म स शिवः स हरिश्चेन्द्र सोऽक्षरः परमस्वराट् ऋगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदं विरूपाक्षं विश्वरूपाय वै नमो नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ शान्ति शान्तिः നാരായണോപനിഷത്ത് सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ अथ पुरुषो हवै नारायणो कामयतः प्रजासृजेयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः
नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायणेवेदगं सर्वं यद्बोधं यच्च भव्यम् निष्कलो निरञ्जनो निर्विकल्पो निराख्यातशुद्धो देव एको नारायणः नद्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येवाक्षरम् नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरम् पदम् यो ह वै नारायणस्याष्टाक्षरम् पदमध्येति अनबभ्रुवः सर्वमायुरेति विन्दते प्राजापत्यगम् रायस्फोटम् गौपत्यम् ततो मृतत्वमश्नुते ततो मृतत्वमश्नुत इति य एवं वेद प्रत्यगानन्दम् ब्रह्मपुरुषम् प्रणवस्वरूपम् अकार उकारमकार इति तानेकथा समपरक्तते ततोमिति यमुक्त्वामुच्यते योगी जन्मसंसारबन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकम् गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनम् तस्मादुदितावन्मात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणम् कारणरूपमकारपरब्रह्मो सर्वशिरो योधीते प्रातरधीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति माध्यन्दिनमादित्यादिभुवोधीयान पञ्चजलादकोपवादयात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् ॐ शान्ति शान्ति शान्तिः श्री सूक्त हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं तामस्यं पुरुषानहम् अस्य पूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवी उपह्वये श्रीर्मादेवी जुषतां तां सोऽस्मितां हिरण्यप्राकारां मातां ज्वलन्तीं वृत्तां तर्पयन्तीं पद्मे स्थिरां पद्मवर्णां तामिमो भवये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यता
भूतान् त्वां वृणे आदित्यवर्णे तपसो जियातो वनस्पतिः समवृक्षोऽधर्मिवः तस्य फलानि तपसानुनन्दु मायान्तरायाश्च भाग्या अलक्ष्मीः उभै उमां देवसः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्ति राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे श्रुतिमासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूदिमसमृद्धिं च सर्वां निर्मल मे गृहारे गन्धद्वारां दुराधर्षां नित्यपुष्टां गरीषिणीम् ईश्वरीकं सर्वभूतानां कामिभो बह्वये श्रियम् मनसः काममाभूतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीशयकायतः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चित्रीतमसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यत्करिणीं यश्रीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनभाविनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् हिन्देयं पुरुषानहम् ॐ शान्ति शान्ति शान्तिः। मेधा सूक्त मेधा देवी जुषमाणाधिशादी भद्रा सुमनस्य माना त्वया जुष्टानुगमाना गुरुक्तान् बृहद्वदेव विदधे सुवीराः त्वया जुष्टविधिर्भवति देवी त्वया ब्रह्मा गदश्रीरुदत्वया त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेधे मेधां महीन्द्रो ददातु मेधां देवी सरस्वती मेधा मे अश्विना उपावारतां पुष्करस्वजा अप्सरासु तया मेधा गन्धर्वेषु जयन्मनः दैवी मेधा सरस्वती सामां मेधा सुरभिर्जुषदागु स्वाहा आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगदीजगम्या ऊर्ध्वस्वती पयसा पिङ्गमाना सामां मेधा सुप्रतीकार्षणां मयि मेधां मयि प्रजां मयि अग्निस्तेजो दधातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो व्राजो दधातु ॐ
प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। അടുത്തത് ശ്രീരുദ്രം നമകം ചമകം. भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवपुतोत इषवे नमः। नमस्ते अस्तु धन्यने बाहुभ्यामुदते नमः। या हरिषु शिवतः शिवं बभूवते धनुः। शिवा शरव्याय तव दयानो रुद्रमृगया। या ते रुद्रशिवा तनूरघोरा पावकाशिनी। तया नस्तनुवा चन्दमया गिरिचन्दाभिचाकशीः। यामिषं गिरिचन्दहस्ते बिभर्षस्तमे। शिवां गिरिप्रदां गुरुमाभिगंसे पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाचावदामसि। यथा न सर्वमिज्जगदयक्ष्मगं सुमनासः। अद्य वोचदधिवक्ता प्रथमो दैन्योऽभिषय। अधीगुंस्य सर्वान् जम्भयन् सर्वांश्च याहुधान्यः। असौ यत्साम्रो नरनरभृत्सुमङ्गलः। ये क्षेमागुं रुद्रा अभितो दिक्षु श्रिया सहस्रजो वैशारुण्येन धीमहि। असौ यो वसः परिनीलग्रीवो विलोहिनः। उदैनं गोपामृतन्नहार्यः। उदैनं विश्वाभूतानि सभृतो मृगयामिनः। तमो अस्तु नीलग्रीवाय सहस्राक्षाय मेधुषे। अधो ये अस्य सत्त्वानो हन्देभ्यो करन्नमः। प्रपञ्चधन्यनस्तमुभयोरात्मियोद्याम्। याश्च देहस्तनिशवः पराता भगवो मम। अवदत्यधनुस्तवं सहस्राक्षशतेषुभि। निशीर्य शल्यानामुखा शिवो नः सुमना भवाम्। विद्यं धनुः कमर्दिनो विशल्यो बाणवागम् पुताम्। अनेशन्नस्येषव आहुरस्य वृषं गतिः। या ते हेतुर्मेनुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजाम्। नमस्ते अस्वायुधाय नाकताय कृष्णवे। उवाभ्यामुदते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो भेदिरस्मान् रक्तु विश्वतः। अघोयमिषुतिस्तवारे अस्मन्निधेहिनम्। नमस्ते सुवर्णविश्वेश्वराय महादेवाय ब्रह्मराय त्रिपुरान्तकाय त्रिवाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये विशान्तपतये। नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये। नमो नमः सरस्विञ्जयाय द्युषीमति पठीनां पतये। नमो नमो बभ्रुजाय दिव्याधिनेनानां पतये। नमो नमो हरिकेशायोपवीताय
नित्ये जगदाम्बरये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूराय हन्याय वनानां पतये नमो नमो लोहिताय स्तमतये वृक्षाणां पतये नमो नमो मन्त्रिदेवानिजाय कक्षाणां पतये नमो नमो भुवन्देवाय उषवीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयति पत्नीनां पतये नमो नमः कृष्णवीराय धावते सप्तनां पतये नमः नमः सहमानाय निर्व्याधिनां पतये नमो नमः करुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिणविदुधिमते तस्कराणां पतये नमो नमो वञ्जने परिवञ्जने सायूनां पतये नमो नमो निजेरवे परिचरायारण्यानां पतये नमो नमः कृताविभ्यो श्रीकागुं सद्भ्यो मुषतां पतये नमो नमः श्रीमद्भ्यो नक्तञ्जलभ्यः प्रवृन्दानां पतये नमो नमः उष्णेशिने गिरिचराय कुलुञ्जानां पतये नमो नमः शिशुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आरण्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयश्चभ्यो विसृजभ्यश्च वो नमो नमोऽस्यभ्यो विद्येभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वभ्यो रावृभ्यश्च वो नमो नमः तिष्ठभ्यो धावभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो शपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः पुराभ्यस्त्रिगुंहरीभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विदूरेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रविभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः स्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः कुञ्जिकेभ्यो शिलालेभ्यश्च वो नमो नमः इषुभ्यो दण्डभ्यश्च वो नमो नमः मृगेभ्यश्च वो नमो नमः शभ्यश्च वो नमः नमो भाय रुद्राय नमः सर्वाय नमः सुपतये नमो नीलग्रीवाय चिदिगन्धाय नमः कमर्दिने युक्तकेशाय नमः सहस्राक्षाय शतधन्वने नमो गिरिजाय श्रीविष्टाय नमो वीरुत्तमाय केतुमते नमो रस्वाय च वामनाय नमो वृद्धे च वर्षीयते नमो वृद्धाय च संवृद्धने नमो अखिलाय च प्रथमाय नमः आशवे चाधिराय नमः शीघ्राय च शीघ्राय नमः ऊर्ध्याय च वसुन्याय नमः क्रोधस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय नमः पूर्वजाय च परजाय नमो मध्यमाय च मध्यभाय नमो जघन्याय च बुद्ध्याय नमः सौभ्याय च प्रतिसर्याय नमो याम्याय च केम्याय नमः उर्वऱ्याय च धन्याय नमः शोक्याय च वसान्याय नमो रण्याय च कक्ष्याय नमः श्रवाय च प्रतिश्रवाय नमः आशुषेणाय चाशुरथाय नमः शूराय चावबिन्दवे नमो वर्मिणे च रोहिणे च नमो बिर्मिणे च कवचिने च नमः सुराय च सुमसेनाय च
नमो दुन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रभृताय च नमो दूताय च प्रहिताय च नमो निरङ्गिणे शुभिमते च नमस्तीक्ष्णे च वीक्षायुधिने च नमः स्वायुधाय च सुधन्वने च नमः कृत्याय च पद्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सहस्याय च नमो आद्याय च मविषन्दाय च नमः कूप्याय च भट्याय च नमो वर्षाय च वर्षाय च नमो वेद्याय च विद्युत्याय च नमः ईद्रियाय च दत्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वासुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः चण्डाय च वसुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो मन्वे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च तन्मयस्कराय च नमः शिवाय च शिवकराय च नमः तीर्थ्याय च कुल्याय च नमः आर्याय च मार्याय च नमः प्रकरणाय चोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः षष्ट्याय च भेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रबध्याय च नमः इदं शिलाय च क्षयनाय च नमः अवर्धिने च पुलस्तये च नमो गोष्ठ्याय च विद्याय च नमः स्तल्प्याय च गेह्याय च नमः काठ्याय च गृहेशाय च नमो हृदयाय च निवेश्याय च नमः पादं संज्ञाय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः पूर्याय च शून्याय च नमः कन्याय च वर्णसज्जाय च नमो उदमानाय च विद्मते च नमः आदिगते च प्रज्ञिगते च नमो किरीभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजिह्वकेभ्यो नमः आनिर्हतेभ्यो नमः आमीभक्केभ्यः येषां पुरुषाणामेषां पशूनामाभेर्मायोमो येषां किञ्जनामहते या ते रुद्रशिवा तनो शिवा विश्वाहरेशति शिवा रुद्रस्य भेषति तयानो मृगजीवसे हिमागं रुद्राय तमसे कवर्णिने जयन्तीराय प्रभरामहे मतिम् यदानश्चमसद्विपदे चतुष्पदे विश्वं पुष्टं रामे अस्मिन्ननादिरम् विराजो रुद्रो मयस्कृति जयन्तीराय नमसा विधेमते यच्छन्दयोश्चमधुरायते पिता तदश्यामतमरुद्रपुत्रणीतौ मानो महान्तमुदमानो अर्भगं मान उच्छन्दमुदमान उच्छिदम् मानो वधीकिरणं मोदमादरं प्रियामानस्तनुवोरुद्ररीरिषः मानस्तोगे तनये मान आयुषिमानो कोषुमानो अश्वरीरिषः वीर्यामानो रुद्रभावितो अविष्मन्तो नमसा विधेमते आराते घोघ्नपुरपुरुषग्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षातनो अतिदेव प्रोह्यराजन शम्मयश्चर्युवर्णाः सुहिंसुदं दत्तसदयुमानं विरन्न भीमं वहस्तमुग्रं विराजविश्वेरुग्रस्तवानो अन्यं दे अस्मन्निव बन्धुसेनाः परिणो रुद्रस्य भेदं विरन्तु परिदेशस्य दुर्मतिरघायोः अवस्थिरामगवद्भ्यस्तमिष्टमेधस्तोगाय कनयाय मृणया मेरुष्टमशिवतमशिवोणः सोम्याभवा परमे वृक्ष आयुधं निधाय कृत्तिवसान
विनादं बिभ्रदागहि विकिरिवरिलोकित नमस्ते अस्तु भगवः यास्ते सहस्रगुं वेदयोन्यमस्मन्निवन्दुताः सहस्राणि सहस्रनामा भुवोस्तव वेदयः तासामीशानो भगवः पराचीनामुदागृहि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् येषागं सहस्रयोजने वधन्यानि जन्मसि अस्मिन् महत्यन्नमेन्द्रयिक्षे भवा अधि नीलग्रीवाशिरिगण्डाः शर्वा अतः क्षमाचराः नीलग्रीवाशिरिगण्डादिवगुं रुद्रामुपस्थिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोकिताः ये भूतानामधिपतयो विशिखासर्पवर्तिनः ये अग्नेषु विविध्यन्ति पात्रेषु विपदोदनाय ये पदां परिरक्षय अयगदायं गृहा ये देवानि प्रचरन्ति सदावन्नो विषङ्गिनः य एलावन्दश्च भूयागं सत्सविशोरुगानिधस्ति तेषागं सहस्रयोजने वधन्यानि जन्मसि नमो ऋग्वेभ्यो ये पृथिव्यां ये एन्दरिक्षे ये विनेषामन्नपादो वर्षमिन्दवर्तेभ्यो दश प्राजेभ्य दक्षिणा दश प्रदेशे दशोदीये दशोर्ध्वासेभ्यो नमस्ते नो मृडयन्तु देयं विष्णो यश्च नो वेत्तिदं वोऽयं वेदधामि त्र्यम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्भक्षीयमामृताः यो रुद्रो अनुनव्यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु सुरन्नायो विश्वस्य क्षेदिभेदस्य यक्षा महेशौ मनसाय रुद्रन्नमो अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेयोऽयं शिवाभिमर्दनः एते सहस्रमयुतं वाचा मृत्यो मर्त्याय हन्दवे तानि यस्य मायया सर्वानवयजामहे मृत्युये स्वाहा मृत्युये स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां निरस्य रुद्रो महाविशान्तकः तेनाप्यायस्व सदाशिवो ॐ शान्ति शान्ति शान्तिः समग्रप्रश्नः अज्ञाविष्णो सयोजसे मामर्धन्तु वाङ्गिरः गृह्णैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयदिश्च मे प्रसिदिश्च मे धीलिश्च मे प्रदुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे द्योतिश्च मे सुभश्च मे प्राणश्च मे मानश्च मे ध्यानश्च मे सुश्च मे चित्तं च महालीलं च मे वाच्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च महोजश्च मे सहश्च महायुश्च मे जरा च आत्मा च मे तनु च मे कर्म च मे ब्रह्म च मे यानि च मे तानि च मे परोपमुखि च मे शरीराणि च मे दैत्यं च महाधिपत्यं च मे मन्युश्च मे वामश्च मे हश्च मे भश्च मे क्षेमा च मे महिमा च मे परिमा च मे प्रतिमा